श्री एकादश मुख हनुमत कवचम। श्री गणेशाय नमः। कुंभोद्भव दया सिंधो श्रुतम हनुमतः परम। यंत्र मंत्रादिकं सर्वं तन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाद्वेदितमुत्सहे। कवचम वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरम्। सनन्दनाय सुमहच्च चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणम्। सर्वसम्पत्प्रदं पुण्यं मृत्यानां मधुस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमानस्य देवता परिकीर्तिता। छन्दोनुष्टुमसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्प्रे बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मानयनः पातु मां वानरेश्वरः। शं बीजरूपः कर्णो मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मण प्राणदायकः। वं बीजार्थयश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः। राम बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। हंसों बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादोपादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रोमा मार्गे यां क्षत्रियान् कृत। दक्षिणे नारसिंहस्तु निरक्तां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वाव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृतक्। ऊर्ध्वं हयाननः पातु गुह्याद्यः सुमुखस्तथा। रामस्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येत् गोप्यं वैकीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्धिदायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचं ज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 पठेत् शुद्धात्मको नरः। एकवारं पठे नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठेन्नायुष्माप्नुयात्। कर्मादेकादशादेव मावर्तञ्जपासुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिः तूष्णीं बभुवेन्दुमुखीं निरीक्ष्य। संहष्टचित्तापि सदा तदीयपादो ननामति मुदा सर्वभर्तुः। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परम्।
यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाद्वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियाया प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरम् सनन्दनाय सुमहच्च चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मृत्यानां मधुस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमानस्य देवता परिकीर्तिता छन्दोऽनुष्टुप्समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्प्रे बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मानयनः पातु मां वानरेश्वरः शं बीजरूपः कर्णो मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थयश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः राम बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् हंसों बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादोपादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रोमा मार्गे यां क्षत्रियान् कृत दक्षिणे नारसिंहस्तु निरक्तां गणनायकः वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः वाव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृतक् ऊर्ध्वं हयाननः पातु गुह्याद्यः सुमुखस्तथा रामस्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्येत् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्धिदायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचं ज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेत् शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठनायुषमाप्नुयात् कर्मादेकादशादेव मावर्तञ्जपासुधिः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभुवेन्दुमुखीं निरीक्ष्य संहष्टचित्तापि सदा तदीयपादो ननामति मुदा सर्वभर्तुः कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाद्वेदितमुत्सहे
कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरम्। सनन्दनाय सुमहच्च चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मृत्यानां मधुस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमानस्य देवता परिकीर्तिता छन्दोऽनुष्टुमसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्प्रे बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनः पातु मां वानरेश्वरः। शं बीजरूपः कर्णो मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थयश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः। राम बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। हंसों बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादोपादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रोमा मार्गे यां क्षत्रियान् कृत। दक्षिणे नारसिंहस्तु निरक्तां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वाव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृतक्। ऊर्ध्वं हयाननः पातु गुह्याद्यः सुमुखस्तथा। रामस्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येत् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्धिदायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचं ज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 पठेत् शुद्धात्मको नरः। एकवारं पठे नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठेन्नायुष्माप्नुयात्। कर्मादेकादशादेव मावर्तञ्जपासुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभुवेन्दुमुखीं निरीक्ष्य संहष्टचित्तापि सदा तदीयपादो ननामति मुदा सर्वभर्तुः। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाद्वेदितमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्नयान्वितं
वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरम्। सनन्दनाय सुमहच्च चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मृत्यानां मधुस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमानस्य देवता परिकीर्तिता छन्दोऽनुष्टुप्छन्दोऽनुष्टुप्समाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्प्रे बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मानयनः पातु मां वानरेश्वरः शं बीजरूपः कर्णो मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थयश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः राम बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् हंसों बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादोपादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रोमा मार्गे यां क्षत्रियान् कृत दक्षिणे नारसिंहस्तु निरक्तां गणनायकः वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः वाव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृतक् ऊर्ध्वं हयाननः पातु गुह्याद्यः सुमुखस्तथा रामस्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्येत् गोप्यं वैकीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्धिदायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचं ज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेत् शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठनायुषमाप्नुयात् कर्मादेकादशादेव मावर्तञ्जपासुधिः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभुवेन्दुमुखीं निरीक्ष्य संहष्टचित्तापि सदा तदीयपादो ननामति मुदा सर्वभर्तुः कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाद्वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियाया प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां
हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरम् सनन्दनाय सुमहच्च चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मृत्यानां मधुस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमानस्य देवता परिकीर्तिता छन्दोनुष्टुमसमाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरीति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्प्रे बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मानयनः पातु मां वानरेश्वरः शं बीजरूपः कर्णो मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थयश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् हंसों बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादो पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मार्गे यां क्षत्रियान् कृत दक्षिणे नारसिंहस्तु निरक्तां गणनायकः वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः वाव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृतक् ऊर्ध्वं हयाननः पातु गुह्याद्यः सुमुखस्तथा रामस्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्येत् गोप्यं वैकीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्धिदायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचं ज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेत् शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठनायुषमाप्नुयात् कर्मादेकादशादेव मावर्तञ्जपासुधिः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभुवेन्दुमुखीं निरीक्ष्य संहष्टचित्तापि सदा तदीयपादो ननामति मुदा सर्वभर्तुः कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाद्वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियाया प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरम् सनन्दनाय सुमहच्च
चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मृत्यानां मधुस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमानस्य देवता परिकीर्तिता छन्दोनुष्टमसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरीति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्प्रे बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मानयनः पातु मां वानरेश्वरः शं बीजरूपः कर्णो मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थयश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः राम बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम् हंसों बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादो पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मार्गे यां क्षत्रियान् कृत दक्षिणे नारसिंहस्तु निरक्तां गणनायकः वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः वाव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृतक् ऊर्ध्वं हयाननः पातु गुह्याद्यः सुमुखस्तथा रामस्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्येत् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्धिदायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचं ज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेत् शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठेन्नायुष्माप्नुयात् कर्मादेकादशादेव मावर्तञ्जपासुधिः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभुवेन्दुमुखीं निरीक्ष्य संहष्टचित्तापि सदा तदीयपादो ननामति मुदा सर्वभर्तुः कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाद्वेदितमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियाया प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरम् सनन्दनाय सुमहच्च चतुरानन भासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं
मृत्यानां मधुस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमानस्य देवता परिकीर्तिता। छन्दोनुष्टुमसमाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्प्रे बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनः पातु मां वानरेश्वरः। शं बीजरूपः कर्णो मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थयश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः। रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। हंसों बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादोपादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रोमा मार्गे यां क्षत्रियान् कृत। दक्षिणे नारसिंहस्तु निरक्तां गणनायकः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वाव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्य मैसान्यां रुद्ररूपधृतक्। ऊर्ध्वं हयाननः पातु गुह्याद्यः सुमुखस्तथा। रामस्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठे सदा। एकादशमुखस्येत् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्धिदायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचं ज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 पठेत् शुद्धात्मको नरः। एकवारं पठे नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठनायुषमाप्नुयात्। कर्मादेकादशादेव मावर्तञ्जपासुधिः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभुवेन्दुमुखीं निरीक्ष्य। संहष्टचित्तापि सदा तदीयपादो ननामति मुदा सर्वभर्तुः। इति श्री एकादश हनुमत्कवचं सम्पूर्णम्।